देवी गते नमो नमः या देवी सर्वभूतेषु उष्णमाय शब्द नमः तस्य नमः तस्य नमः तस्य नमो नमः या देवी सर्वभूतेषु चैतन्य हृदयते नमः तस्य नमः तस्य नमः तस्य नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमः तस्य नमः तस्य नमः तस्य नमो नमः या देवी सर्वभूतेषु नेत्ररूपेण संस्था नमः तस्य नमः तस्य नमः तस्य नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्था नमस्तस्यै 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 नमो या देवी सर्वभूतेषु छायारूपेण संस्था नमः तस्य नमः तस्य नमः तस्य नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था